श्री लक्ष्मी नृसिंह अष्टोत्तरशतनामस्तोत्रम्। नारसिंहो महासिंहो दिव्यसिंहो महाबलः उग्रसिंहो महादेवः स्तम्भजश्चोग्रलोचनः रौद्रः सर्वाद्भुतः श्रीमान् योगानन्दस्त्रिविक्रमः हरिः कोलाहलश्चक्री विजयो जयवर्धनः पञ्चाननः परब्रह्मा चाघोरो घोरविक्रमः ज्वलन्मुखो ज्वालामाली महाज्वालो महाप्रभुः निटिलाक्षः सहस्राक्षो दुर्निरीक्ष्या प्रतापनः महादंष्ट्रायुधः प्राज्ञश्चण्डकोऽपि सदाशिवः हिरण्यकशिपुध्वंसी दैत्यदानवभञ्जनः गुणभद्रो महाभद्रो बलभद्रः सुभद्रकः कराळो विकराळश्च विकर्ता सर्वकर्तृकः शिंशुमारस्त्रिलोकात्मा ईशः सर्वेश्वरो विभुः भैरवाडम्बरो दिव्याश्चाच्युतः कविमाधवः अधोक्षजोक्षरः शर्वो वनमालीवरप्रदः विश्वम्भरोद्भुतो भव्यः श्रीविष्णुः पुरुषोत्तमः अनघास्त्रो नखाश्रश्च सूर्यज्योतिः सुरेश्वरः सहस्रबाहुः सर्वज्ञ सर्वसिद्धिप्रदायकः वज्रदंष्ट्रो वज्रनखो महानन्दः परन्तपः सर्वमन्त्रैकरूपश्च सर्वयन्त्रविदारणः सर्वतन्त्रात्मको व्यक्तः सुव्यक्तो भक्तवत्सलः वैशाखशुक्लभूतोत्थशरणागतवत्सलः उदारकीर्तिः पुण्यात्मा महात्मा चण्डविक्रमः वेदत्रयप्रपूज्यश्च भगवान् परमेश्वरः श्रीवत्साङ्कः श्रीनिवासो जगद्व्यापी जगन्मयः जगत्पालो जगन्नाथो महाकायोद्विरूपभृत् परमात्मा परञ्ज्योतिर्निर्गुणश्च नृकेसरी परतत्त्वं परन्धाम सच्चिदानन्दविग्रहः लक्ष्मी नृसिंह सर्वात्मा धीरः प्रह्लादपालकः। इदं लक्ष्मी नृसिंहस्य नाम्नामष्टोत्तरशतं त्रिसन्ध्यं यः पठेद्भक्त्या सर्वाभीष्टमवाप्नुयात्। इति श्री नृसिंहपूजाकल्पे श्री लक्ष्मी नृसिंहाष्टोत्तरशतनामस्तोत्रम्।